एकोनविंशः सर्गः तपस्विनी वर्णनम्। तस्मिन्नेव तदकाले राजपुत्री त्वनिन्दिता रूपयौवनसम्पन्नं भूषणोत्तमभूषितं ततो दृष्ट्वैव वैदेही रावणं राक्षसाधिपं प्रावेपतवरारोहा प्रभाते कदली यथा आच्छाद्योदरमोरुभ्यां बाहुभ्यां च पयोधरौ उपविष्टां विशालाक्षीं रुदन्तीं वरवर्णिनीं दशग्रीवस्तु वैदेहीं रक्षितां राक्षसीगणैः ददर्श सीतां दुःखार्तां नावं सन्नामिवार्णवे असंवृतायाम् आसीनां धरण्यां संशितव्रतां छिन्नां प्रपतितां भूमौ शाखामिव वनस्पतेः मलमण्डनचित्राङ्गीं मण्डनार्हाम् अमण्डितां मृणालीपङ्क्तिदिग्धेव विपाति न विपाति च समीपं राजसिंहस्य रामस्य विदितात्मनः सङ्कल्पहयसंयुक्तैर्यान्तीमिव मनोरथैः शुष्यन्तीं रुदतामेकां ध्यानशोकपरायणां दुःखस्यान्तम् अपश्यन्तीं रामां राममनुव्रताम् वेष्टमानां तथाविष्टां पन्नगेन्द्रवधूमिव धूप्यमानां गृहेणेव रोहिणीं धूमकेतुना वृत्तशीलकुले जाताम् आचारवति धार्मिके पुनः संस्कारमापन्नां जातामिव च दुष्कुले अपूतेनापवादेन कीर्तिं निपतितामिव आम्नायानामयोगेन विद्यां प्रशिथिलामिव सन्नामिव महाकीर्तिं श्रद्धामिव विमानितां प्रज्ञामिव परीक्षीणाम् आशां प्रतिहतामिव आयतीमिव विध्वस्ताम् आज्ञां प्रतिहतामिव दीप्तामिव दिशं काले पूजाम् अपहृतामिव पद्मिनीमिव विध्वस्तां हतशूरां चमूमिव प्रभामिव तमोध्वस्ताम् उपक्षीणामिवापगां वेदीमिव परामृष्टां शान्तामग्निशिखामिव पौर्णमासीमिव निशां राहुग्रस्तेन्दुमण्डलाम् उत्कृष्टपर्णकमलां वित्रासितविहङ्गमां हस्तिहस्तपरामृष्टाम् आकुलां पद्मिनीमिव पतिशोकतुरां शुष्कां नदीं विस्रावितामिव परयामृजयाहीनां कृष्णपक्षनिशामिव सुकुमारीं सुजाताङ्गीं रत्नगर्भगृहोचितां तप्यमानामिवोष्णेन मृणालीमचिरोद्धृताम् गृहीतामालितां स्तम्भे यूथपेन विना कृतां निःश्वसन्तीं सुदुःखार्तां गजराजवधूमिव एकया दीर्घया वेण्या शोभमानामयत्नतः नीलया नीरदापाये वनराज्यमहीमिव उपवासेन शोकेन ध्यानेन च भयेन च परीक्षीणां कृशां दीनाम् अल्पाहारां तपोधनाम् आयाचमानां दुःखार्तां प्राञ्जलिं देवतामिव भावेन रघुमुख्यस्य दशग्रीव पराभवम् समीक्षमाणां रुदतीम् अनिन्दितां सुपक्ष्मताम्रायत शुक्ललोचनाम् अनुव्रतां राममतीव मैथिलीं प्रलोभयामास वधाय रावणः। इत्यार्षे
श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये सुन्दरकाण्डे एकोनविंशः सर्गः।